विशदे तिरङ्गे ज्योतिर्मयं चन्द्रकर्णावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधादिसङ्गे तुलाद्रितुङ्गे विमोदावसन्तं तमर्जुनं मल्लिकपूर्वम् एकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशम्। कावेरिकानर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपूरे वसन्तं ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यन्दाकिनी शाकिनीका समाजै निषेव्यमानं विशितासनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भूतहितं नमामि। सूताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्यै श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं नियतं नमामि। याम्ये सदङ्गे नगरे तिरङ्गे विभूषिताङ्गं विविधैश्च भोगै सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दम् अथ पापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पादकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। महात्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रै सुरासुरैर्यक्षमहोरगाध्यै केदारमीशं शिवमेकमीडे। लीलापुरे रम्यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजेच्च। इति श्रीद्वादश ज्योतिर्